अथ श्री सूर्यस्तुतिः। प्रातःकाले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। प्रकाशं प्रकाशेन ज्ञानेनैवन्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्ततोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैवोत्पन्ना दृष्टिर्वृष्टेरन्नं ततः सुखं प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूर्यतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभाषान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्यं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमिति स्वर्णेति स सूर्य इति कथ्यते स्वरूपं योदिष्ट एवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथास्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वरा भूतः तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योऽग्निनीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः अन्यनाम धर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णभर्गाय ते नमः। नमो मरीचये तुभ्यं आदित्यैते नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे। सहस्रार्समये तुभ्यं घृणिरेत्य नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे। मार्तण्डाय नमस्तुभ्यं नमो द्युमग्नये निशं। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामत्सस्वयतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः। वायुयोरन्तरं नास्ति च्वान् सच्चित्सुखमितौ। आरोग्यमैश्वर्यपारविद्या सद्बुद्धिमेवं च सततं सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुति पठतश्च। प्रातःकाले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। प्रकाशं प्रकाशेन ज्ञानेनैवन्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्ततोत्साहश्चोष्णता प्राणधारणं यस्मात्तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैवोत्तपना दृष्टिर्वृष्टेरन्नं ततः सुखं प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूर्यतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभाशान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्यं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमिति स्वर्णेति स सूर्य इति कथ्यते स्वरूपं योदिष्ट एवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथास्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभूतः तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योऽग्निनीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः अन्यनामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णभर्गाय ते नमः। नमो मरीचये तुभ्यम् आदित्यैते नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे। सहस्रार्समये तुभ्यं घृणिरेत्य नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे। मार्तण्डाय नमस्तुभ्यं नमो द्युमग्नये निशं। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामत्सस्वयतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः। वायुयोरन्तरं नास्ति च्वान् सच्चित्सुखमितौ। आरोग्यमैश्वर्यपारविद्या सद्बुद्धिमेवं च सततं सुसङ्गम् भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुति पठतश्च। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। प्रकाशं प्रकाशेन ज्ञानेनैवन्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्ततोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैवोत्तपना दृष्टिर्वृष्टेरन्नं ततः सुखं प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूर्यतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद्भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभाशान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्यं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमिति स्वर्णेति स सूर्य इति कथ्यते। स्वरूपं योदिष्ट एवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथास्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभूतः तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योऽग्निनीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः अन्यनामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे खगाय पूषणे भर्गाय स्वर्णभर्गाय ते नमः। नमो मरीचये तुभ्यम् आदित्यैते नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वैजातवेदसे। सहस्रार्समये तुभ्यं घृणिनेत्य नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे। मार्तण्डाय नमस्तुभ्यं नमो द्युमग्नये निशं। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामत्सस्वयतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः। वायुयोरन्तरं नास्ति च्वान् सच्चित्सुखमित्तौ। आरोग्यमैश्वर्यपारविद्या सद्बुद्धिमेवं च सततं सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुति पठतश्च। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। प्रकाशं प्रकाशेन ज्ञानेनैवन्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्ततोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैवोत्तपना दृष्टिर्वृष्टेरन्नं ततः सुखं प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूर्यतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभाशान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्यं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमिति स्वर्णेति स सूर्य इति कथ्यते। स्वरूपं योदिष्ट एवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथास्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वराभूतः तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योऽग्निनीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः अन्यनामधर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्ययामित तेजसे। नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूषणे भर्गाय स्वर्णभर्गाय ते नमः। नमो मरीचये तुभ्यम् आदित्यैते नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे। सहस्रार्समये तुभ्यं घृणिनेत्य नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमो द्युमग्नये निशं। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामत्सस्वयतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः। वायुयोरन्तरं नास्ति च्वांसच्चित्सुखमितौ। आरोग्यमैश्वर्यपारविद्या सद्बुद्धिमेवं च सततं सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुति पठतश्च। प्रातः काले च यो ब्रह्मा मध्याह्ने विष्णुरुच्यते सायंकाले च यो रुद्रस्तं सूर्यं प्रणतोऽस्म्यहम्। सृष्टिस्थितिलयादीनां कारणं यस्त्रिमूर्तितः जगतेति यः प्रोक्तस्तं सूर्यं प्रणतोऽस्म्यहम्। अञ्चतीत्यात्मनो लक्ष्म यस्मिन् स्पष्टं विभासते स्वयं प्रकाशरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। प्रकाशं प्रकाशेन ज्ञानेनैवन्तरं च यः प्रकाशयति विश्वात्मा तं सूर्यं प्रणतोऽस्म्यहम्। यं विनैवात्र चैतन्यं न कोऽपि लभते यतः सर्वचैतन्यरूपोऽयं तं सूर्यं प्रणतोऽस्म्यहम्। क्रियाशक्तिस्ततोत्साहश्चोष्णता प्राणधारणं यस्मात् तेजः प्रेरणा च तं सूर्यं प्रणतोऽस्म्यहम्। यस्यैवोत्तपना दृष्टिर्वृष्टेरन्नं ततः सुखं प्रत्यक्षं दृश्यते लोके तं सूर्यं प्रणतोऽस्म्यहम्। सूर्यतेनेन विश्वं यत् सविता तेन कथ्यते सर्वसृष्टेः कारणं यस्तं सूर्यं प्रणतोऽस्म्यहम्। सूर्याद् भवन्ति भूतानि सूर्येण पालितानि तु यस्मादुपनिषद्ब्रूते तं सूर्यं प्रणतोऽस्म्यहम्। यत्प्रभाशान्तिदा रात्रौ चन्द्रे तारागणेषु च निखिलं भाति यद्भासा तं सूर्यं प्रणतोऽस्म्यहम्। आदित्योऽसौ यतो ब्रह्म श्रुतिभिर्गीयते मुहुः एकमेवाद्यं तस्मात् तं सूर्यं प्रणतोऽस्म्यहम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमम्। मृत्योर्मामृतं यस्तु तमसो ज्योतिरुत्तमं गमयत्यसतः सच्च तं सूर्यं प्रणतोऽस्म्यहम्। य ओमिति स्वर्णेति स सूर्य इति कथ्यते स्वरूपं योदिष्ट एवं तं सूर्यं प्रणतोऽस्म्यहम्। रज्जुसर्पस्य रज्जुः सत्यरूपं यथा तथा विश्वस्य सत्यरूपो यस्तं सूर्यं प्रणतोऽस्म्यहम्। यथास्मिन् द्विचन्द्रत्वं तथैवाज्ञानयोगतः यस्मिन् जीवेश्वरा भूतः तं सूर्यं प्रणतोऽस्म्यहम्। यथैव व्योऽग्निनीलत्वं यथा नीरं मरुस्थले यस्मिन् माया तथा मिथ्या तं सूर्यं प्रणतोऽस्म्यहम्। प्रद्योतनाच्च खद्योतो लोकबन्धुस्त्रयीतनुः अन्यनाम धर्ता यस्तं सूर्यं प्रणतोऽस्म्यहम्। मित्राय रवये तुभ्यं सूर्ययामित तेजसे नमो भ्राजिष्णवे तुभ्यं भानवे विश्वहेतवे। खगाय पूषणे भर्गाय स्वर्णभर्गाय ते नमः। नमो मरीचये तुभ्यम् आदित्यैते नमो नमः। दिवाकराय चार्काय सवित्रे भास्कराय च नमो ज्योतिः स्वरूपाय नमो वै जातवेदसे। सहस्रार्समये तुभ्यं घृणिनेत्य नमो नमः। हिरण्मयाय दिव्याय नमो वै विश्वचक्षुषे। मार्ताण्डाय नमस्तुभ्यं नमो द्युमग्नये निशं। चैतन्याय नमस्तुभ्यं विश्वप्राणाय ते नमः। नमस्ते ब्रह्मरूपाय नमस्ते कर्मसाक्षिणे नमो ज्ञानविनाशाय नमो ज्ञानप्रदाय च। पाहि मे पुरतो नित्यं पृष्ठतोऽधस्तथोर्ध्वतः वामत्स्वयतश्चैव सर्वतः पाहि मे सदा। अहं त्वं च त्वमेवाहं ब्राह्मणश्चैकरूपतः। वायुयोरन्तरं नास्ति च्वान् सच्चित्सुखमितौ। आरोग्यमैश्वर्यपारविद्या सद्बुद्धिमेवं च सततं सुसङ्गं भक्तिं च भुक्तिं च विमुक्तभावं प्राप्नोति सूर्यस्तुतिपठतश्च।